चित्रगर्दभः जिप्पिः लेखिका उर्मिला एल्लप्पन्। आफ्रिकायाः तृणमयप्रदेशे स्थितम् एकं लघुतडागं गन्तुं जिप्पिः सुदीर्घं मार्गक्रमणम् अकरोत्। त्वरया एव तृषाशमनं कृत्वा सः चिञ्चावृक्षस्य शीतलायां छायायां विश्रामार्थम् उपाविशत्। स्वः स्वप्तुम् ऐच्छत्, किन्तु कण्डुवशात् असुखम् अन्वभवत्। बहुदिनेभ्यः तस्य सम्पूर्णं शरीरं मत्कुणैः आक्रान्तम् आसीत्। वामतः दक्षिणतः च स्वपुच्छम् आन्दोल्य सः तान् निवारयितुं प्रायतत। क्रमशः एकैकेन पादेन भूमिं ताडयित्वा सः तेभ्यः मुक्तिं प्राप्तुं प्रायतत। सः एकसार्धं 4 पादैः भूमौ प्रहारम् अपि अकरोत्। सः स्वशरीरं वृक्षस्कन्धे अघर्षत्। स्वदीर्घजिह्वया स्वकीयं वदनं लीढ्वा सः मत्कुणेभ्यः मुक्तिं प्राप्तुं प्रायतत, परन्तु न कोऽपि उपायः सफलः अभवत्। मत्कुणः कथम् अपि न निरगच्छन्। न पुच्छाभिघातः, न च लेहनं, न वा घर्षणं, नापि ताडनं तेभ्यः मुक्तिम् अददात्। अन्ततः सः एतावान् श्रान्तः त्रस्तः च अभवत् यत् पादौ उपरि कृत्वा सः भूमौ अलुठत्। विशालचिञ्चावृक्षस्य शाखायाम् उपविष्टौ 2 विहगौ तस्य दृष्टिपथम् आगतौ। तौ उच्चैः रवम् अकुरुताम्, अन्योन्यं वीक्ष्य नेत्रसङ्केतं च अकुरुताम्। अथ तौ धरायाम् अपि पतितौ। अहो, अद्भुतम् एतत्! कीटभक्ष, अपि त्वं सम्यक् असि? अहं सम्यक् अस्मि। अयम् अहं कीटभक्षः। अहम् अस्मि कीटभक्षिका। सव्रीडं स्मितं कुर्वन् जिप्पिः उदतिष्ठत्। भोः, भवन्मेलनेन सन्तोषः जातः। अहं जिप्पिः। त्वं रुचिरैः जिह्वालौल्यकरैः मत्कुणैः व्याप्तः असि। कीटभक्षः कीटभक्षिका च जिप्पेः पृष्ठे उपाविशताम्। सुस्वादुः हन्त जिप्पिः न्यश्वसत्। अहं तु पूर्णतया त्रस्तः अस्मि एतैः। बहुप्रयासैः अपि अहं तेभ्यः मुक्तिं प्राप्तुम् असमर्थः अस्मि। जिप्पे, आवां क्षुधार्तौ स्वः। आवाभ्यां मत्कुणाः रोचन्ते। किम् आवाम् एतान् सर्वान् कष्टप्रदान् मत्कुणान् खादेव? कीटभक्षः कीटभक्षिका च अपृच्छताम्। निश्चितं मम अतिथि भवतम्, जिप्पिः सानन्दम् उवाच। खगौ आरब्धवन्तौ। तौ जिप्पेः वदनात् पादेभ्यः च मत्कुणान् चञ्चुभ्याम् अगृह्णीताम्। तौ जिप्पेः उदरं पृष्ठं च स्वच्छम् अकुरुताम्। उदरभरणे खगयोः सौकर्यं स्यात् इत्यतः चित्रगर्दभः जिप्पिः स्थिरः अतिष्ठत्। अन्ततः सर्वे एव सुखिनः आसन्। चित्रगर्दभः सन्तापजनकैः मत्कुणैः मुक्तः अभवत्। खगद्वयं च स्वादुभोजनतृप्तिम् अन्वभवत्। भवद्भ्यां ते कष्टप्रदाः मत्कुणाः मम शरीरात् निष्कासिताः, अतः भूरिशः धन्यवादाः। आवाभ्यामेव निःशुल्क मत्कुणभोजनस्य कृते कृतज्ञतासमर्पणं करणीयम्। यथा कीटभक्षिके जिप्पेः साहाय्यं कुरुतां, तथा अन्योन्यम् उपकुर्वन्तः जन्तवः सहकारस्य प्रतीकाः भवन्ति। Hey there! Don't forget to like and share this video. Also, please leave your comments below.